कस्य न दोषाय प्रीतिः कस्य न भूतये दर्पः कस्य न पाताय नोन्नत्यै कस्य नम्रता अयि प्रीतिभाव प्रपूरिताः द्वेषादिभाव व्यतिरिक्ताः अस्मदीयाः प्रियाः दर्शकाः साभिनवाङ्कं पुनः प्रत्यागतः नारायण दत्तः अहं स्वस्ति नमः समर्पयामि सर्वेभ्यः। अये नम्राः दर्पतः दूरङ्गताः हि संस्कृतस्निग्धाः स्नेहिलाः प्रियवीक्षकाः एषा अहं दीप्तिः अपि पुनः प्रत्यर्पयामि नमः स्वकम्। दर्शकाः संस्कृतं प्रति स्नेहसन्दर्शनेन सह अपेक्षा एषा अपि अस्माकं यत् संस्कृति संवर्धनाय इतोपि अधिकप्रयासाः करणीयाः इति। समीचीनम् उक्तं भवता। तावद् उक्तमपि अस्ति यत् आरब्धं हि कार्यं न त्यजन्ति उत्तमजनाः। सत्यं यतः आरब्धकार्याः भवन्ति ये ते एव अन्ततः भवन्ति अधिगतसाफल्याः प्राप्तश्रियः च एतदेव प्रतिबोधयति सुभाषितम् अस्मदीयम् एतत्। आरभेतैव कर्माणि श्रान्तः श्रान्तः पुनः पुनः कर्माण्यरभमाणं हि पुरुषं श्रीर्निषेवते पुरुषं निषेवते। सफलता न मिलने पर भी बार बार कर्म किए जाने चाहिए क्योंकि कर्म का आरंभ करने वाले मनुष्य को अंततः विजय श्री की प्राप्ति होती ही है। Even in the face of failure, never give up trying. As one who ceaselessly tries to push back failures is bound to succeed in the end. शोभनम् प्रारब्धकार्याः भवन्ति ये ते स्वश्रमद्वारा स्वप्रारब्धमपि परिवर्तितुं शक्नुवन्ति इति तु नूनम्। उचितम् एतत्। एतदेव दरीद्रष्टुम् अवगन्तुं वा प्रारब्धं प्रारभ्यमाणं च सर्वं मुख्यघटनाक्रमं हि साप्ताहिकं प्रस्तुमः वयं प्रवाहि वार्ता प्रस्तुत्या। देशे पुनः संवर्धमानं कोरोना संक्रमणम् आलक्ष्य बुधवासरे प्रधानमन्त्री नरेन्द्र मोदी सर्वराज्यानां मुख्यमन्त्रिभिः साकम् आभासीय माध्यमेन विमृष्टवान्। प्रधानमन्त्री उक्तवान् यत् गतसप्ताहेभ्यः संक्रमणे यावती वृद्धिः दरीदृश्यमाना तदाधारेण वक्तुं शक्यं यत् संक्रमणम् एतत् न साम्प्रतमपि अस्ति पूर्णतः दूरं गतम् इति। अत एव सर्वैः अवधानतापूर्वकमेव स्थातव्यम्। प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे सायंकाले स्वीये आवासे सिक्खधर्मस्य प्रतिनिधिमण्डलं सम्मिल्य तान् सम्बोधितवान्। प्रधानमन्त्री उक्तवान् यत् गुरुद्वारागमनं सेवाकार्येषु समययापनं प्रसादग्रहणं सिक्खपरिवारेषु निवासः च मम जीवनस्य अभिन्नाङ्गत्वं भजन्ते। तेन एतदपि उक्तं यत् अस्माकं गुरवः अस्मान् सेवां शौर्यं च शिक्षितवन्तः। प्रधानमन्त्रिणा नरेन्द्र मोदिना स्वीया समप्रवासावधौ 7 नवकर्कचिकित्सालयाः उद्घाटिताः। अस्मिन् अवसरे दीफू इत्यत्र प्रधानमन्त्री सन्दिष्टवान् यत् यत्र केन्द्रराज्यरूपं प्रशासनद्वयं भवति तत्र सर्वेषां विकासः विश्वासः प्रयासः च सर्वविधकार्येषु फलं प्रयच्छन्ति। प्रधानमन्त्री नरेन्द्र मोदी यूक्रेन संकटक्रमे मे मासे यूरोप प्रवासार्थं तत्परः भूत्वा रूस यूक्रेनयोः प्रवर्तमानसंघर्षं समापयितुं त्रिराष्ट्राध्यक्षान् मेलिष्यति। ध्यातव्यमेतत् यत् सः यूरोपीयदेशत्रयस्य अपि यात्रां सम्पादयिष्यति। कर्णाटकस्य बेंगलुरु नगरे क्रीड्यमानायां खेलो इंडिया इत्येतस्य विश्वविद्यालयीय प्रतियोगितायां मुख्यायोजकस्य जैन विश्वविद्यालयस्य प्रभुत्वं दरीदृश्यमानमस्ति। एतद् विश्वविद्यालयीयाः प्रतियोगितायां हि एतस्यां सर्वतः अधिकानि पदकानि स्वायत्तीकृत्य शीर्षस्थानं सन्ति भजमानाः। पद्मश्री सम्मानालंकृतस्य संस्कृत महाकवेः श्री भाष्यं विजयसारथिवर्यस्य सारस्वतोत्सवम् उद्दिश्य त्रिदिवसीया राष्ट्रीय संगोष्ठी उस्मानिया विश्वविद्यालयेन संस्कृताकादमी द्वारा च आयोजिता।
केन्द्रीय विश्वविद्यालयस्य राजीव गांधी परिसरे 30 वार्षिकोत्सवः सद्यः एव सुसम्पन्नः। दक्षिणाम्नाय श्री शारदापीठस्य जगद्गुरूणां श्री श्री विधुशेखर भारती महास्वामिनां सन्निधौ शास्त्रेषु अध्यधिकाङ्कभाजः छात्राः स्वर्णपदकन्यासपुरस्कारादिभिः वर्धापिताः। श्रुताः दृष्टाः च साप्ताहिक्यः प्रमुखाः वार्ताः अस्माभिः। वस्तुतः मुख्य घटनाक्रमे प्रति सप्ताहं पर्वादीनाम् अपि उल्लेखः यथाशक्यं भारते एव सम्भवम्। सम्यक् सम्भावितं भवत्या। दर्शकाः जानन्ति एव भवन्तः यत् गुरुतेग बहादुरस्य अतुल्यं दिव्यं च हौतात्म्यम् अभिलक्ष्य अचिराद् आचरितं 400तमं प्रकाशपर्व इति। तदेव प्रकाश पर्व यत् प्रख्यापयति गुरोः तेग बहादुरस्य कीर्ति प्रसारिकां शौर्यगाथां हि भव्याम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना अपि एतत् पर्व आलक्ष्य तदीय शौर्यं प्रति सादरं सश्रद्धं च कार्तज्ञं प्रकटितम्। आयान्तु गुरु तेग बहादुरस्य अतुल्यं हि शौर्य गाथा स्मारकं वृत्तम् एतत् परिपश्यामः। भारतस्य सतत सत्पुरुष परंपरायां सिक्ख गुरुणाम् अस्ति अग्रगण्य स्थानम्। सिक्ख गुरुभिः न केवलम् आध्यात्मिकी चेतना प्रसारिता अपितु अन्यायं विरुध्य धर्म सत्ययोः रक्षायै सर्वोच्च हौतात्म्यस्य उदाहरणमपि प्रस्तुतम्। तेषु एव सिक्ख गुरुषु अद्वितीयः परिगण्यते नवमगुरुः गुरु तेग बहादुर वर्यः। तदीयं 400तमं प्रकाशपर्व सश्रद्धं सोत्साहं च आचरितः मुख्य समारोहः राजधान्याः दिल्ल्याः रक्तदुर्गे अस्य मासस्य 21तमे दिनाङ्के। रक्तदुर्गस्य विशाल प्राङ्गणं गुरु तेग बहादुर वर्यस्य अन्य सिक्ख गुरूणां च विशालैः चित्रचलचित्रादिभिः सज्जितम् आसीत्। तत्र उपस्थिते जनसमूहे प्रधानमन्त्री नरेन्द्र मोदी गुरु तेग बहादुरस्य अतुल्यं हि हौतात्म्यं सश्रद्धं स्मारितवान्। साथियों, ये लाल किला कितने ही अहम कालखंडों का साक्षी रहा है। इस किले ने गुरु तेग बहादुर साहब की शहादत को भी देखा है और देश के लिए मर मिटने वाले लोगों के हौसले को भी परखा है। आजादी के बाद के 75 वर्षों में भारत के कितने ही सपनों की गूंज यहां से प्रतिध्वनित हुई है। नवम सिक्ख गुरोः गुरु तेग बहादुरस्य जन्म विक्रम संवत्सरस्य 8सप्तत्यधिक-षोडशशततमे वर्षे वैशाख मासस्य पंचमतिथौ अर्थात् आधुनिक दिनदर्शिकानुसारं ख्रीस्ताब्दे 21अधिक-षोडशशततमे वर्षे जातम् आसीत्। तस्य पिता षष्ठः गुरुः हरगोविन्दवर्यः, माता च नानकीवर्या आसीत्। यदा काश्मीरीय पंडितानाम् एकं दलं गुरुवर्यं स्वीय प्राणान् रक्षयितुम् अभ्ययाचत तदा गुरुः आश्वासितवान् यत् सः औरंगजेब समक्षं स्वयं प्रस्तावं नीत्वा गमिष्यति यत् यदि औरंगजेबः माम् इस्लाम धर्मं स्वीकारयेत् तदा काश्मीरीय पंडिताः अपि एतं स्वीकरिष्यन्ति। आततायी औरंगजेबः गुरुं तत्सहयोगिनः च निगडीकृत्य धर्म परिवर्तनाय मृत्युवरणाय च उद्घोषयत्। परं स वीरवरः गुरुः दृढतया आत्मविश्वासपूर्वकं धर्म परिवर्तनं न्यक्कृतवान्। औरंगजेबः तत्सहयोगिनः च भ्रातृमतिदासं, भ्रातृसतिदासं, भ्रातृदयालं च क्रूरतापूर्वकं हतवन्तः। किन्तु गुरुणा तेग बहादुरवर्येण सत्यम् अनन्तः न एव त्यक्तम्। अन्ततः आततायिना औरंगजेबेन तदीय शिरश्छेदनं कृतम्। औरंगजेब की आतताई सोच के सामने उस समय गुरु तेग बहादुर जी हिंद दी चादर बनकर, एक चट्टान बनकर खड़े हो गए थे। इतिहास गवाह है कि वर्तमान समय गवाह है और ये लाल किला भी गवाह है कि औरंगजेब
और उसके जैसे अत्याचारियों ने भले ही अनेकों सिरों को धड़ से अलग करा, लेकिन हमारी आस्था को वो हमसे अलग नहीं कर सका। दिल्लीस्थस्य चान्दनी चौक इत्येतस्य समीपस्थितं शीशगंज गुरुद्वारा साहिब इत्येतद् गुरुद्वारम् अद्य अपि गुरोः तेग बहादुर वर्यस्य अमरहौतात्म्यं संस्मारयन् राजते। सम्यक् एतेन वृत्तेन पुनरपि जाता सुदृढ़ा धारणा मम यत् शस्त्रेण संरक्षिते एव राष्ट्रे सर्वतः शास्त्र रक्षा संभवा। शास्त्रम अस्तु, शास्त्र शब्द द्वारा स्मरणं में आयाति गणना शास्त्रम उतवा गणित शास्त्रम। सम्यक् गणना परं हि ज्योतिष शास्त्रम कल्पांतर्गतं च शुल्बादि सूत्रम सर्वं ननु गणित शास्त्र स्वरूपमेव। सरलया रोचिकया च रीत्या गणना यथाशक्यं जानीयुः सर्वे, एतदर्थं बहुभिः पुरुषैः आयासितमस्ति पुरा अधुना अपि। एतेषु एव जनेषु राजते प्रतिभान्वितः सरलः च गौरव टेकरीवालः यदि वैदिक गणित पांडित्य विषये आम स्वयं प्रधानमन्त्रिणा नरेंद्र मोदिना मन की बात इत्याख्ये मनोगत कार्यक्रमे विज्ञापितम्। आयान्तु तेन एव सह साधितं संवादं पश्यामः, सुरुचिपूर्वकं च अवगच्छामः वैदिक साहित्यान्तर्हितं गणित माहात्म्यम्। वार्तावल्याः विशेष संवादक्रमे अद्य अस्माभिः सह अस्ति महान् वैदिक गणितज्ञः गौरव टेकरीवालः। महोदय, अत्र भवतां स्वागतम् अस्ति। Thank you so very much, sir, for inviting me to your show. It's a real pleasure and honor to be here. वैदिक गणितस्य प्रवर्तकानां श्री भारती कृष्ण तीर्थवर्याणाम् अस्माकं देशस्य गणितस्य विकासे महद् योगदानम् अस्ति। एतस्य गणितज्ञस्य जीवनदर्शनस्य विषये अस्मद्दर्शकान् बोधयतु। Swami Sri Bharati Krishna Tirthaji Maharaja was born in 1884 till 1960. He worked very, very hard to preserve the ancient Indian culture, and he rediscovered the Ganita Sutras, also called Math Sutras. He had written a book called Vedic Mathematics, which was published in 1965, post his death. And in that book, he gave 16 sutras by which anyone can calculate faster compared to the traditional system. So, for me, all the origins of Vedic mathematics are in that book. You can pick it up, you can do addition, subtractions, multiplications, divisions, and other higher maths as well in that book. And all the secrets have been given. And the best part is that these are all algebraically proven. So all the methods which we have there have been proven scientifically using mathematics and algebra. Thus, it becomes a standard, a new way to do maths. वयं जानीमः यत् वैदिकगणितेन विद्यार्थिनः तीव्रगत्या गणनां कर्तुं शक्नुवन्ति। एतदतिरिच्य विद्यार्थिनां केषां मानसिककौशलानां विकासः वैदिकगणितेन भवति? The first thing I want to tell you that you develop your mental faculties by practicing Vedic mathematics. It is a very natural and very cohesive way of doing calculations. For example, how do you read? You read from left to right. How do you read Hindi? You also read it from left to right. But when you calculate in mathematics, you do it right to left. In Vedic mathematics, you also calculate left to right. So it's a natural way in which the brain works. Also, I would like to add that the methods are very visual in nature. For example, there's a sutra. It's called, translated, it's called vertically and crosswise. In that sutra, you need to apply the rules of vertically and crosswise, which is very visual. So you can develop your right brain activities and faculties also. I would also like to add that Vedic maths improves mental health of students. Students get depressed with the thought of mathematics.
the fear of mathematics overwhelms them. So Vedic maths settles them down, calms them down, gives them the secret of mental health, keeps them happy and overjoyed and interested in mathematics. Overall, speed improves and their confidence and self-esteem also, which is very required in today's generation. Vedic maths also fosters entrepreneurship. I would like to also say that right now we have a startup culture in our country. We have a startup ecosystem, Indeed. and you can have your own startup with Vedic maths. You can promote Vedic maths, which is a local thing from India, to the world. We can take it global. So why can't we be more vocal, as our Honorable Prime Minister says, vocal about local by taking it global? Lastly, I would like to say the last and the best benefit of Vedic maths is that it makes India self-reliant. अहं मन्ये यत् भारते वैदिकगणितस्य प्रचार-प्रसारकार्यं सरलम् अस्ति। वैश्विकस्तरे एतस्य प्रचारार्थं भवता केषां कष्टानाम् अनुभवः कृतः? When I started with teaching it, it became a passion. And the passion became a movement when I was first invited abroad. This is in 2009. I was invited to the Middle East. And you'll be surprised to know that I was surprised to know that point in time that there's a huge, huge Indian diaspora abroad. You have them in Middle East, the United States, Europe, and even in South Africa. So when I went abroad, I was interacting. The level of mathematics in children was not very positive when I went abroad. And the parents were looking for solutions because there were not many teachers also to teach them the kind of level of math which is required in their curriculum. So that is where Vedic math steps in. It became easy for me to start taking classes and workshops abroad. Later on, as things developed, as the internet developed, we stopped our workshops abroad. We stopped our seminars abroad because everything could be done in a very cost-effective way from India itself. Then I thought, why can't we make India the maths capital of the world? So we started the teachers training program by which we started training and building our capacity. And that is how we started a movement. Initially, it was difficult. We didn't know whether we'll get many students or not. So we, of course, bootstrapped and started generating referrals. We made a website. We started digital marketing. And sooner than later, people started talking to us. अद्यतनः एषः विशिष्टसंवादः वैदिकगणितस्य चमत्कारस्य दर्शनं विना सफलः न भविष्यति। अतः अस्माकं दर्शकानां ज्ञानवर्धनार्थं वैदिकगणितस्य भवतः प्रियसूत्ररत्नानाम् अत्र प्रदर्शनं करोतु। I'm so very proud to present to you one of the finest methods of Vedic maths. So in Vedic math, there are two kind of methods. One, which is a general type, which can be applied to all the numbers. But in Vedic math, you also have special techniques. These special techniques help you to do calculations with specific numbers, and you can really, really match them very, very simply and easily. So I'm going to share with you how to calculate 99 into 97 in less than 5 seconds flat. So you see, 99 and 97, they're both near to 100, right? So you can say that 100 is their base. And then on the right hand side, you write the difference of 99 from 100. So 99 is above 100 or below 100, right? So It's below 100. 99 is below 100. By how much? One. It's below by 1, right? Yeah. Absolutely. So what we do, on the right hand side, we write minus 0, 1. Okay? For 97 is also less than 100 by 3. By 3. So we write minus 0, 3. 3. Right? So we now apply the rule, which is we subtract crosswise. Okay? We subtract crosswise. So 99 minus 3 is 96. 96. Exactly. And you can also do the other way.
which is 97 minus 01. It is That also 96. also gives you 96. Absolutely. And the second part of the answer, you just need to multiply 03 with 01 vertically, right? You multiply 03 with 01 vertically, and you get your answer 9603. 9603. That's your answer. We have designed a program. We call it the pre-Vedic program, where we prepare them for what's coming up. We give them concepts such as finger counting. You can do your basic calculations like skip counting, where they learn how to add, where they learn how to subtract, where they learn how to multiply on the finger itself. So we teach children how to do multiplication by 9 on the fingers. Generally, by 9, they find it very difficult, okay? But if you make it a play game for them, class 2, class 3, very junior school students, they love it. So how about just focusing on my hands here, right? So this is a 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. I repeat, 1, 2, 3, 4, 5, 6, 6, 7, 8, 9, 10. So if I have to say do 1 times 9, right? If I have to do 1 times 9, so I fold the first finger, which is here. Okay, and how many fingers remain? 9. You have 9 fingers remaining, right? You count. And so 1 times 9 is 9. 9. And that's very fine. So then we do 1 time or 2 times 9, right? So you fold your second finger, which is this, right? You fold this. You have 1 finger on the left here. How many fingers this side? You have 8 fingers this side, right? So 1 and 8 is 18, 18. right? वैदिकगणितस्य वैशिष्ट्यं प्रस्तोतुं महोदय भूयो भूयो धन्यवादः. Thank you so very much, sir, for inviting me to this amazing show and for giving me this opportunity to talk about and share my experiences with Vedic maths to your audiences. It's my honor and privilege to be here. Thank you so very much, sir.